ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। श्रीगुरुभ्यो नमः। वन्दे संस्कृतमातरम्। सर्वेभ्यः नमस्काराः। सर्वेभ्यः सौरमानयुगादिपर्वणः हार्दिकशुभाशयाः। इदानीम् अस्मिन् कुतूहलघट्टे स्मः यत्र रंगमंचे एकत्र वासवदत्ता पद्मावती चेटी ते सन्ति। अन्यत्र विदूषकः उदयनः। विदूषकः का प्रिया इति पृच्छति। जस्ट द प्रीवियस स्लाइड आई विल शो वन्स एंड का भवतः प्रिया तदानीं तत्र भवति वासवदत्ता इदानीं पद्मावती वा इति विदूषकः पृच्छति। तदा राजा वदति, किमिदानीं भवान् महति बहुमानसङ्कटे मां न्यस्यति? वै आर् यु पुटिङ्ग् मी इण्टु एन् आक्वर्ड् सिचुयेशन्? बहुमानसङ्कट इत्युक्ते तद् वक्तुं द्वन्द्वभावना यदस्ति तत्। अतः पद्मावती वदति, हला यादृशे सङ्कटे निक्षिप्तः आर्यपुत्रः सा अपि तथैव वदति। यतः यद्यपि एते इच्छतः पद्मावती च वासवदत्ता उदयनस्य मनसि किम् अस्ति इति द्वयोः अपि समानतया कुतूहलः अस्ति। यतः पद्मावती नवविवाहिता अस्ति, वासवदत्ता तु उदयनस्य प्रियपत्नी अस्ति। अतः महाराजः किं वदेत्? वासवदत्ता चिन्तयति मां विस्मृतवान् वा इति तस्याः चिन्ता। पद्मावती पुनः वासवदत्ताम् एव स्मृत्वा मम विषये प्रीतिः न्यूना भवति वा इति तस्याः चिन्ता। एवम् उभयोः तयोः एव भिन्न भिन्न चिन्ता अस्ति। तदा पद्मावती उदयनस्य विषये सन्तापं सूचयति। यादृशे सङ्कटे निक्षिप्तः आर्यपुत्रः, एषः विदूषकः किं कृतवान्, कीदृशपरिस्थितौ मम आर्यपुत्रः अस्ति इति किञ्चित् सहानुभूतिं प्रकटयति। वासवदत्ता आत्मगतं सा चिन्तयति, अहं च मन्दभागा, अहं हीनभाग्या हीनपुण्या। यतः इदानीं किं वदेत् सः? मम त्यागः सर्वं एवं व्यर्थं भवति यदि सः वदति पद्मावती एव प्रिया इत्युक्ते तस्याः चिन्ता। तदा विदूषकः त्वरयति, स्वैरं स्वैरं भणतु भवान्। स्वैरम् इत्युक्ते वितौट् एनी रिजर्व् आर् हेसिटेशन्, किमपि सङ्कोचं विना वदतु। एकोपरता अपरा सन्निहिता, एका उपरता उपर तत्र सन्धिः, एका उपरता, एका पत्नी मृता अस्ति, अपरा असन्निहिता। सन्निहिता इत्युक्ते समीपे अस्ति, असन्निहिता इत्युक्ते समीपे नास्ति। अतः निस्सङ्कोचं वदतु। तदा राजा वदति, वयस्य न खलु ब्रूयां, भवान्स्तु मुखरः, कदापि न वदामि। यतः भवान् मुखरः इत्युक्ते अत्यन्तवाचाली, यु आर् वेरि वेरि टाकेटिव्, सर्वत्र गत्वा वदति। वयं तु इदानीं पद्मावत्याः आस्थाने, पद्मावत्याः राजभवने अतिथि भूत्वा अहम् अस्मि। इदानीं यत् किमपि वदति चेत् बहु कष्टं भवति इति। पद्मावती तत् श्रुत्वा चिन्तयति, एतावता भणितम् आर्यपुत्रेण, तस्याः मनसि किञ्चित् व्यथा भवति। यतः एतावता by telling so भणितम् आर्यपुत्रेण, whatever he had to tell, that means that silence speaks a lot. If he loved Padmavati more, he would have definitely voiced his opinion without any hesitation. Still, if he is hesitating, that means definitely वासवदत्ता तस्य मनसि अस्ति इति। एतावता भणितम् आर्यपुत्रेण, स्वगतं सा किमपि अन्येभ्यः न वदति। तथा तद् विदूषकः, भोः सत्येन शपे कस्मापि न आख्यास्ये, एषा सन्दष्टा मे जिह्वा। सत्येन शपे, we do this आणे, सत्येन शपे, अहं सत्य शपथं करोमि, ऐ वौ आर् वौच्, कस्मै अपि, तत्र सन्धिः अस्ति, अत्रापि वान्तादेशसन्धिः, कस्मै अपि न आख्यास्ये,
अहं कस्मैचिदपि न वदामि, ऐ विल् नाट् रिवील् दिस् टु एनिबडी, एषा सन्दष्टा मे जिह्वाम्। एवम् एवं करोति जिह्वा many times. That means if he bites his tongue, that means he is not going to, that is taking an oath, and also that look, like sometimes, look here, I have zipped my lips, tatha vadamah khalu, tatha esha sandashta me jihva, say look here, I have bitten my tongue. राजा नोत्साहे सहे वक्तुं सः पुनः वदति, न न मम तु वक्तुम् इदानीम् अहं न प्रभवामि, न उत्साहे इत्युक्ते नाट् इण्ट्रेस्टेड् इत्यपि भवति, नाट् इण्ट्रेस्टेड् टु टेल्, दट् ऐ विल् नाट् टेल्, दट् मीन्स् पद्मावती अहो अस्य पुरोभागिता, पुरोभागिता मीन्स् impertinency, he is persistently forcing the king to tell, अथवा अत्र मूर्खता तथापि भवति, अहो अस्य पुरोभागिता, एतावता हृदयं न जानाति, वाट् इस् किम् एषः विदूषकः, सः पूर्वमेव उक्तवान्, तद् न अवगच्छति वा, तस्य मित्रम् एषः तदपि न अवगच्छति वा इति तस्य विषये किञ्चित् कुपिता भवति। विदूषकः किं न भणति मम, अनाख्याय अस्मात् शिलापट्टकान् न शक्यम् एकपदमपि गन्तुम्, एषः रुद्धो अत्र भवान्। सः किं करोति, इदानीं लतामण्डपे उभावपि स्तः, अनाख्याय किमपि न उक्त्वा, अस्मात् शिलापट्टकात्, अस्मिन् तत्र बहिः उपविष्टवन्तौ द्वावपि, अस्मात् शिलापट्टकात्, from this bench, stone bench, न शक्यम् एकपदमपि गन्तुम्, इत्युक्ते भवान् कुत्रापि गन्तुं न शक्नोति, you cannot move even one step further, एष रुद्धो अत्र भवान्, look here, I have stopped your way, I have, you cannot move further, तथा रुद्धः इत्युक्ते अवरुद्धः, तस् कुत्रापि गन्तुम् असमर्थः, तत्रैव स्थगितः इति सः विदूषकः तथा नाटयति। किं बलात्कारेण, किं अत्यन्त बलात्कारं कृत्वा, आग्रहं कृत्वा मम उत्तरम् इच्छति किम् इति, इस् इट् बै फोर्स्, विदूषकः आम् बलात्कारेण, he agrees, तेन हि पश्यामस्तावत्, then राजा also, he is also stubborn, okay let us see, तेन let us see what happens, तेन हि पश्यामः तावत्, द्वयोः मध्ये किञ्चित् एवमेव हास्यार्थम् एवं ते उभयोः मध्ये। विदूषकः देन् विदूषकः he says, प्रसीदतु प्रसीदतु भवान्, वयस्य भावेन शापितोऽसि, यदि सत्यं न भणसि, ultimately he says, प्रसीदतु प्रसीदतु, calm down, वयस्य भावेन शापितोऽसि, this is the ultimate this thing, if I am your friend, then on my this thing, or on that friendship, I vouch, or I शपथं करोमि, वयस्य भावेन, यदि भवान् इदानीं न वदति, आवयोः मित्रता एव अद्य एव अस्मिन् क्षणे एव भवान् मम मित्रमपि न, अहमपि भवतः मित्रं न इति, यदि सत्यं न भणसि वदसि, का गतिः श्रूयताम्, सः वदति, इदानीं किं करोमि, एवम् एषः मित्रता वयस्य भावेन शापितोऽसि इति वदति, इदानीं कथं वा एतस्मात् उपायान्तरं नास्ति एव इति सः चिन्तयति, तदा वदति, पद्मावती बहुमता मम यद्यपि रूपशीलमाधुर्यैः वासवदत्ताबद्धं न तु तावन्मे मनोहरति, पद्मावती बहुमता मम यद्यपि रूपशीलमाधुर्यैः वासवदत्ताबद्धं न तु तावन्मे मनोहरति, सः वदति, पद्मावती मम यद्यपि बहुमता रूपशीलमाधुर्यैः, यद्यपि
पद्मावती मम बहुमता तथापि इति अस्माभिरेव तद् अध्याहारः तथापि तावत् मे मनो न हरति यथा वासवदत्ता बद्धं मे मनः तावत् न तु हरति. So even though by reason of her beauty, virtue and sweetness I hold Padmavati in high regard, she has no hold on my heart which is firmly attached to Vasavadatta. रूपशीलमाधुर्यैः पद्मावती रूपवती अस्ति, सा सुन्दरी अस्ति. शीलम् इत्युक्ते सा अत्यन्त सुशीला सदाचारा अस्ति. वेरी कल्चर्ड. माधुर्य वेरी पोलैट् इन् हर् मैनरिसम्स्. सर्वमस्ति यद्यत् वधूषु अन्विष्यते अथवा पत्नी गुणाः ये अपेक्षिताः ते सर्वे पद्मावत्यां सन्ति. यद्यपि मम बहुमता इत्युक्ते यद्यपि सा अत्यन्तप्रिया अस्ति तथापि इत्युक्ते सौन्दर्य सच्चारित्र्य प्रीति रूपशीलमाधुर्यैः पद्मावती मम अत्यन्त अधिक प्रीतिसम्मता अस्ति. तथापि वासवदत्ता बद्धं मे हृदयं मे मनः वासवदत्तायाम् एव लग्नं वासवदत्तायाम् एव मम मनः बद्धः अस्ति. मै मैण्ड् इस् बाउण्ड् बै हर् लव् तावत् मे मनः न हरति. तथा यथा वासवदत्ता मम चित्तापहारिणी अस्ति तथा पद्मावती नास्ति. अत्र तस्य प्रीत्यतिशयं वासवदत्तायां सः वदति. वासवदत्ता एतत् श्रुत्वा भवतु दत्तं वेतनम् अस्य परिखेदः इत्युक्ते अत्र वियोगस्य दुःखम् अस्ति खलु. दत्तं वेतनम् अस्य परिखेदस्य. I really got तत्पूर्वतनपद्यम् आर्याछन्दः मात्राछन्दः. सा वदति वेतनम् इत्युक्ते पेय्ड् अस्य परिखेदस्य वेतनं दत्तं. दट् मीन्स् ऐ हेव् बीन् अवार्डेड् इत्युक्ते मम एतादृश दुःखस्थितिः यदस्ति अथवा यत् अग्निदुरन्तकारणेन अहम् उदयनेन वियुक्ता अस्मि अनन्तरं दुःखम् अनुभवन्ती अस्मि. एतादृश दुःखपरिस्थितेः बहुमानं पुरस्कारः अथवा पारितोषिकम् अद्य दत्तम्. अत्यन्त करुणामृतम् उदयनस्य वचनम् इति. अहो अज्ञातवासोऽप्यत्र बहुगुणः सम्पद्यते. सा वदति अज्ञातवासः इदानीम् अविदितस्थितौ अस्ति. Nobody knows who she is, Vasavadatta. So though I'm in disguise or though I have been though I have been like a commoner in Padmavati's Rajya or along with her, Bahugunah Sampadhyate. It's very, very awarding, whatever I heard. This is more rewarding. Though I have been in disguise or though I'm not like a queen, these words of Udayana are very, very, they are making me very happy. That means I feel blessed or my sacrifice, it has fructified. Cheti. Bhartradarike. Adakshinyah khalu bharta. She is very, very, she is always favorable to Padmavati. She doesn't like Udayana speaking like this. Bhartradarike. Adakshinyah khalu bharta. पश्यतु कथं वदति अदाक्षिण्यः किञ्चिदपि
दाक्षिण्यं नास्ति। दाक्षिण्यम् इत्युक्ते किं तद्दिने उक्तवती, दाक्षिण्यपरः नायकः सर्वासु पत्नीषु समान अनुरागी अस्ति। किम् एवम् एषः वदति इति तस्याः मनसि किञ्चित् कोपः। दाक्षिण्यः खलु भर्ता, पद्मावती हला मामैवं। सा तु अत्यन्त सुसंस्कृता अस्ति। अनन्तरं सा जानाति किमर्थम् उदयनः तथा उक्तवान् इति। स दाक्षिण्य एव आर्यपुत्रः, यः इदानीमपि आर्यायाः वासवदत्तायाः गुणान् स्मरति। अत्र सर्वत्र सन्धिः अस्ति। स दाक्षिण्यः एव आर्यपुत्रः, यः इदानीम् अपि आर्यायाः वासवदत्तायाः गुणान् स्मरति। किमर्थं तथा अदाक्षिण्य इति वदति? तथा नास्ति, सः दाक्षिण्यरहितः नास्ति, स दाक्षिण्यः एव। इत्युक्ते दाक्षिण्यम् अस्ति, यतः वासवदत्तायाः इदानीम् अपि इत्युक्ते यद्यपि अत्र वासवदत्ता नास्ति, तस्याः वियोगे अपि अथवा विरहे अपि वासवदत्तायाः गुणान् स्मरति। इत्युक्ते सः अत्यन्त उदात्तपुरुषः, यः मृतपत्न्याः उत्तमगुणान् इदानीमपि स्मरति। अतः सः दुष्टः न, अनन्तरं दाक्षिण्यसहितः एव अस्ति। यतः सा तु अत्यन्तप्रिया भार्या आसीत्। इदानीं पुनः द्वितीयविवाहः सम्पन्नः इति कारणेन पूर्वतनपत्न्याः सद्गुणान् न विस्मरति। अतः स दाक्षिण्यः एव इति सा समर्थयति। वासवदत्ता तस्याः महान् सन्तोषः भवति, भद्रे अभिजनस्य सदृशं मन्त्रितम्। पूर्वमपि तथैव उक्तवती, यु स्पीक् बिफिटिंग युवर् नोबल बर्थ। अभिजन इत्युक्ते दट् नोबल बार्न्। भवती तु सत्कुलप्रसूता, अतः सदृशं मन्त्रितं। सत्कुलप्रसूतजनाः यादृशं वदन्ति तथैव चिन्तितं भवत्या इति प्रशंसां करोति। राजा वदति, उक्तं मया, भवान् इदानीं कथयतु, का भवतः प्रिया? तदा वासवदत्ता, इदानीं पद्मावती वा? इदानीं महाराजेन उत्तरं तु उक्तम्, अतः सः वदति, उक्तं मया, हैस् स्पोकन्, हैव् टोल्ड्। भवान् इदानीं कथयतु। इदानीं भवतः समयः, भवान् वदतु। पुनः भवतः प्रिया का? तदा वासवदत्ता, तदानीन्तन राज्ञी वासवदत्ता वा, इदानीं पद्मावती वा इति महाराजः अपि पृच्छति। पद्मावती हसित्वा हसन्ती वदति, आर्यपुत्रोऽपि वसन्तकः संवृत्तः। ओ, उदयनः अपि वसन्तकः यथा आचरितवान् तथैव एषः अपि तथैव, सा यत् कृतवान् तदेव, हिस् कापिङ्ग् वसन्तक इति वदति विदूषक। किं मे विप्रलपितेन? उभेऽपि तत्र भवत्यो मे बहुमते। किं मे विप्रलपितेन? I blabber something or it's a baseless talk. अहं यत् किमपि वदामि, मम स्थानं किम्? अहं केवलं विदूषकः। अहं यत् किमपि वदामि तस्य किं मूल्यम् अस्ति वा? न। किं मे विप्रलपितेन? उभे अपि तत्र भवत्यो मे बहुमते। उभे इत्युक्ते वासवदत्ता, तदानीन्तन वासवदत्ता, इदानीन्तन पद्मावती, उभे अपि, द्वे अपि तत्र भवत्यौ, राज्ञौ तत्र भवति इत्युक्ते गौरव सम्बोधनं। मे बहुमते, बोत् आर् मै फेवरेट्। वैदेह्या मामेवं बलात् श्रुत्वा किम् इदानीं नाभिभाषसे? वैदेह्या इत्युक्ते इट्स् जस्ट् लैक् telling, oh fool or idiot, some like that. माम् एवं बलात् श्रुत्वा किम् इदानीं नाभिभाषसे? पूर्वं किं कृतवान्?
बलात्कारेण अनन्तरं मित्रतायाः उपरि शपथं कृत्वा यदि न वदति एकपदमपि अग्रे गन्तुं न शक्नोति इति सर्वं माम् एवं भायितवान्। इदानीं माम् एवं बलात् श्रुत्वा मम मुखात् बलात् उत्तरं प्राप्य किम् इदानीं नाभिभाषसे? इदानीम् एवं अत्यन्तचातुर्येण उभे अपि बहुमते इति वदति वा? किं न अभिभाषसे? यु आर् नाट् टेलिङ्ग्, दट् मीन्स् clearly you are not telling who is whom you love, whom you like more. विदूषकः किं मामपि बलात्कारेण? सः वदति, ओ यथा अहं बलात्कारं कृतवान् पुनः भवान् अपि तदेव करोति वा? अथ किं बलात्कारेण? आम् इति वदति महाराजः। तेन हि शक्यं श्रोतुम्। अस्तु वदतु, तेन हि शक्यं श्रोतुम्। तेन हि न शक्यं श्रोतुम्। If that is so, if you are telling, if you are forcing me to tell, then aham tu sarvatha na vadami. Tena hi न शक्यं श्रोतुं, मम उत्तरं श्रोतुम् अशक्यम्। इत्युक्ते सः एवं नटति, प्रसीदतु प्रसीदतु महाब्राह्मणः। ओ एषः ब्राह्मणः कुपितः, प्रसन्नः भव इति महाराजः अपि किञ्चित् एतदपि न अभिनयः एव। स्वैरं स्वैरम् अभिधीयताम्। Exactly, Raja is doing whatever Vidushaka told. Earlier Raja was also, he pretended to be angry. Then he said prasidatu. Then he told like that. Swairam swairam abhidiyatam. Swairam nisankocham अथवा किमपि संकोचं विना वदतु। इदानीं शृणोतु भवान्। विदूषकस्य वाक्यानि प्राकृतभाषायां सन्ति तत्र। अस्तु, इदानीं शृणोतु भवान्। तत्र भवती वासवदत्ता मे बहुमता। तत्र भवती इत्युक्ते महाराज्ञी अथवा राजकुमारी प्रसङ्गानुगुणं तथा भवति। अत्र तु सा तु देवी महिषी एव आसीत्। तत्र भवती वासवदत्ता मे बहुमता, अहं ताम् इच्छामि। बहुमता इत्युक्ते सा प्रीतिपात्रा इत्युक्ते गौरव आदरपात्रा अथवा अधिकसम्मता। तत्र भवती पद्मावती तरुणी दर्शनीया अनहङ्कारा मधुरवाक् सदाक्षिण्या। पश्यतु, सः वासवदत्तायाः विषये तथा किमपि न वदति, एवं गुणानाम् आवलीम् अत्र वदति। पद्मावती तरुणी, सा युवतिः अस्ति, दर्शनीया सुन्दरी अस्ति, अनहङ्कारा किञ्चिदपि अहङ्कारः नास्ति, अत्यन्त नम्रा विनयवती अस्ति, मधुरवाक् यदा यदा सा वदति श्रोतुम् अत्यन्त मधुरम् अस्ति। इत्युक्ते कटु किमपि न वदति। सदाक्षिण्या सर्वेषु विषयेषु समान गौरवं दर्शयति। तरुणी दर्शनीया अनहङ्कारा मधुरवाक् सदाक्षिण्या। अयं च अपरो महान् गुणः स्निग्धेन भोजनेन मां प्रत्युद्गच्छति, कुत्र न खलु गता आर्यवसन्तका इति। सः उक्तवती, सः सर्वदा भोजनप्रियः एव। सा अन्यदेकं गुणं पद्मावत्याः इच्छति, यत् अयं च अपरो महान् गुणः। सः वदति, एतत् सर्वम् अस्ति एव, सा युवती अस्ति, द्रष्टुं सुन्दरी अस्ति, किञ्चिदपि अहङ्कारः नास्ति, मधुरभाषिणी, दाक्षिण्यपरा, सर्वम् अस्ति, किन्तु अन्यः महान् गुणः, श्रेष्ठः गुणः अस्ति, स्निग्धेन भोजनेन। स्निग्धभोजन इत्युक्ते स्निग्ध स्नेहपूर्ण इति, दट् मीन्स् वित् डेलिकेसीस् दट् आर् फ्रैड्। स्निग्धेन भोजनेन मां प्रत्युद्गच्छति, सा माम् अन्विष्य आगच्छति। कुत्र न खलु गता आर्यवसन्तका इति। Especially she shows so much of favoritism when it comes to these delicacies, and she comes with the plate with these delicacies, searching for me. Where did Vasantaka go? Where did Arya Vasantaka go? Evam uktva sa तथा एतदपि करोति। अतः इत्युक्ते सा एव
सा एव अधिकप्रिया इति। यथा उदयनः उक्तवान्, यद्यपि पद्मावत्यां सर्वगुणाः सन्ति तथापि मम मनः वासवदत्ता एव हरति इति सः उक्तवान्। अत्र एषः इत्युक्ते उभयोः, वासवदत्तायाः तथा पद्मावत्याः मनसि किञ्चित् समाधानं। वासवदत्ता, ओहो, उदयनस्य मनसि अहम् इदानीमपि अस्मि इति एतस्याः किञ्चित् दुःखशमनं भवति। पद्मावती, ओहो, एषः वसन्तकः मां मम प्रशंसां करोति। भासा इस् he is very very he deals with this topic very delicately. He doesn't want to make anybody unhappy. अतः एषः वदति, इत्युक्ते सारांशः पद्मावती एव अधिकप्रिया इति। तदा वासवदत्ता पुनः स्वगतं, भवतु भवतु वसन्तका, स्मर इदानीम् एतत्, स्मरेदानीम् एतत्, स्मर इदानीम् एतत्। सा मनसि एव वदति, अस्तु अस्तु, यदा पुनः अहं वत्सदेशम् उदयनेन सह आगच्छामि, यदा आवयोः मेलनं भवति, तदा एतत् सर्वं स्मृत्वा अहं करोमि. We'll say if somebody has told, if we overhear somebody telling something, yes, you wait and wait and watch. तथा वदामः खलु, तथा स्मर इदानीम् एतत्. All these are very very casual talkings. संस्कृतभाषायाम् एवमेव अत्यन्त सहजतया, पूर्वम् एतदेव व्यवहारभाषा आसीत्, तथा वयं चिन्तयामः तत्र सर्वं very very in Sanskrita means it has to be very formal. There is no loose talk. इत्युक्ते the way we converse very normally, तथा प्रान्तीयभाषासु तथा संस्कृते नास्ति इति वयं चिन्तयामः। किन्तु यदा नाटकेषु एतादृशवाक्यानि पश्यामः, अत्यन्तसहजतया, पौराणिकनाटकं तु भिन्नं, किन्तु एतादृशसामाजिकनाटकेषु एते सामान्यजनाः, स्त्रियः, महिलाः, पुरुषाः, तत्र चेटी, सर्वेषाम् अत्यन्तसहजतया यत् इदानीं वयं वदामः तथैव तेषामपि भवति। अतः नाटकस्य भाषा स्वप्नवासवदत्तस्य तत्रापि अत्यन्त उत्तमा अस्ति। अस्तु, राजा वदति, भवतु भवतु वसन्तका, सर्वमेतत् कथयिष्ये देव्यै वासवदत्तायै. Their minds are Udayana and Vasavadatta. Even you will see agree in the next slides also, you will see how almost they think alike. Even he is telling, Sarvametat kathayishye devyai Vasavadattaye. Aham yada tam melishyami तस्य सर्वं वदामि इति वदति। तत्क्षणं विदूषकः, अविधा वासवदत्ता, कुत्र वासवदत्ता, चिरात् खलु परता वासवदत्ता, अविधा, पुनः दट्सन लैक् अलास् एक्स्क्लमेशन्, वासवदत्ता, कुत्र वासवदत्ता, वेर् इस् दट् वासवदत्ता, चिरात् खलु परता वासवदत्ता, लाङ्ग् बेक् शी इस् डेड्, बहुकालात् पूर्वमेव सा मृता। राजा इदानीं तत्क्षणं स्मरति, इदानीं कुत्र अस्मि, वासवदत्ता नास्ति इति। पुनः पुनः तस्य स्मरणं भवति, तस्य पुनः परिहारः भवति, तथा सविषादम्, एवम् उपरता वासवदत्ता, ओ एवं, अहं तु किमपि विस्मृतवान् एव। तत्र अविधा इति कदा पाठान्तरे अविहा इत्यपि अस्ति, सा तु नास्ति खलु, सविषादम्, अत्यन्त खेदेन सह वदति। एवम् इत्युक्ते, ओ सत्यं खलु, एवम् अभवत् खलु, उपरता वासवदत्ता, सा तु मृता, इदानीं नास्ति इत्युक्ते प्रश्नः, इत्युक्ते सः जानाति, तथापि विदूषकं सत्यं स नास्ति खलु, एवं पृच्छति। वयस्य अनेन परिहासेन व्याक्षिप्तं मे मनस्त्वया, ततो वाणी तथैवेयं पूर्वाभ्यासेन निःसृता। अनेन परिहासेन व्याक्षिप्तं मे मनस्त्वया, ततो वाणी तथैवेयं
पूर्वाभ्यासेन निःसृता। अनेन परिहासेन मे मनः त्वया व्याक्षिप्तम्। ततः इयं वाणी पूर्वाभ्यासेन तथा एव तथैव इयम् इति अस्ति। एकवारं पदच्छेदं कृत्वा वदामि। अनेन परिहासेन व्याक्षिप्तं मे मनः त्वया। ततः वाणी तथा एव अयं पूर्वाभ्यासेन निःसृता। अनेन परिहासेन मे मनः त्वया व्याक्षिप्तं। ततः इयं वाणी पूर्वाभ्यासेन तथा एव निःसृता। सः वदति व्याक्षिप्तम् इत्युक्ते bewildered. That means I was carried away somewhere. Anena parihasena, you kept on asking me who is dearer to you. By this by these words of you, my mind got somewhere. Vyakshiptam. Even it somehow escaped the thought that Vasavadatta is no more. ततः इयं वाणी पूर्वाभ्यासेन निःसृता. The old habit, that means my mind is still it's not accepting the fact that Vasavadatta is not there. इत्युक्ते दुःखेन सः वदति. ततः वाणी तथा एव इयं पूर्वाभ्यासेन. पूर्वं वासवदत्तां बहु स्मरामि स्म. अतः पूर्वतन अभ्यासेन निःसृता. I have uttered these words इति पुनः विषादेन वदति. पद्मावत्याः बहु किं एषः एवं करोति विदूषकः इति तस्य विषये. रमणीयः खलु कथायोगो नृशंसेन विसंवादितः. रमणीयः खलु रमणीयः खलु कथायोगः. अत्यन्त रमणीयसन्निवेशः आसीत्. यद्यपि सः वासवदत्तां स्मृतवान्, तथापि एषः तस्याः पुनः विषये मृता इति पुनः स्मारयित्वा नृशंसः किञ्चिदपि दयारहितः विसंवादितः. एतेन सर्वं विनाशितः. एतादृश सुखसन्दर्भः एतेन वराहेण नष्टः. वासवदत्त आत्मगतम्. भवतु विश्वस्तास्मि. अहो प्रियं नाम ईदृशं वचनम् अप्रत्यक्षं श्रूयते. किन्तु अत्र वासवदत्तायाः मनसि महान् सन्तोषः भवति. भवतु विश्वस्ता अस्मि. विश्वस्ता इत्युक्ते मम सम्पूर्णविश्वासः अस्ति. अहो प्रियं नाम ईदृशं वचनम् अप्रत्यक्षं श्रूयते. यत् प्रत्यक्षे वयम् अस्माकं विषये प्रशंसां शृणुमः, तत्र तत्क्षणे सन्तोषः भवति. किन्तु यदा अपरोक्षप्रशंसा भवति, तत्र वयं न भवामः. तत्रापि अत्र अन्यदपि अस्ति. एषा वासवदत्ता आवन्तिका इति वेषे अस्ति. Otherwise, how do we know that good words were spoken about us? अत्र तु वासवदत्ता स्वयं स्वस्याः विषये प्रीतिवचनानि प्रशंसावाक्यानि शृणोति. अतः she says, प्रियं नाम ईदृशं वचनम् अप्रत्यक्षं श्रूयते. This is the best thing. प्रियं नाम ईदृशं वचनम् अप्रत्यक्षं श्रूयते. The words, good अथवा praising words about you, which you hear in your absence, that is the best thing. सर्वेषाम् एवमेव खलु. अस्माकं पुरतः यानि प्रियवाक्यानि भवन्ति तत्तु अन्यत्. किन्तु अस्माकम् अनुपस्थितौ यद् भवति तस्य इतोपि अधिकमूल्यं भवति. विदूषकः धारयतु भवान्.
अनतिक्रमणीयो हि विधिः ईदृशम् इदानीम् एतत्। सः वदति धारयतु इत्युक्ते किञ्चित् होल्ड् युवर् सेल्फ् तथा, यतः इदानीं सा नास्ति, एतेन धैर्यं धरतु इति, धारयतु। द्विवारं यदा वदति तत्र किञ्चित् एम्फसैसिङ्ग्। अनतिक्रमणीयो हि विधिः इत्युक्ते किम्? अत्र एतस्य एतादृश सर्वं फेट् तत् सर्वम् अस्ति खलु, अनतिक्रमणीयः इति विधिः। केनापि विधिः प्रबलं, विधेः प्राबल्यम् अस्ति, अतः न केनापि विधेः उल्लङ्घनं कर्तुं शक्नुमः। देर् इस् अ सुभाषिता, हरेणापि ब्रह्मणापि कदाचन ललाटलिखिता रेखा परिमार्ष्टुं न शक्यते। तो ब्रह्मा, it says, we always say brahma baraha vidhi baraha. Vidhi is nothing but brahma, though he himself writes, whether it is Hari or Hara or Trimurtis, once it is written lalata likhita rekha parimashtum na shakyate, nobody can wipe out the fate. That means that has been written, that we are destined to enjoy or suffer, whatever it is. Anatikramaniyah hi vidhi ईदृशम् इदानीम् एतत्. दिस् केनाट् बि दिस् अवस्था, दुःखावस्था यदस्ति ईदृशमेव, तस्य अन्य उपायः नास्ति। वयस्य न जानाति भवान् अवस्थां कुतः? सः स्मारयति राजा, किं मम अवस्थां भवान् न जानाति वा? कुतः? दुःखं त्यक्तुं बद्धमूलोऽनुरागः स्मृत्वा याति दुःखं नवत्वं, यात्रा क्लेशा यद् विमुच्येह बाष्पं, प्राप्तानृण्या याति बुद्धिः प्रसादम्। दुःखं त्यक्तुं बद्धमूलोऽनुरागः स्मृत्वा याति दुःखं नवत्वं, यात्रा क्लेशा यद् विमुच्येह बाष्पं, प्राप्तानृण्या याति बुद्धिः प्रसादम्। दुःखं त्यक्तुं बद्धमूलः अनुरागः स्मृत्वा याति दुःखं नवत्वं, यात्रा तु एषा यत् विमुच्य इह बाष्पं, प्राप्त अनृण्या याति बुद्धिः प्रसादम्। आङ्ग्ल अनुवादं पठामि। It is hard to forget a deep-rooted passion. Memory constantly revives one's sorrow. It is the way of life that only after paying its tribute of tears does the mind redeemed regain tranquility. अन्वयं वदामि। बद्धमूलः अनुरागः त्यक्तुं दुःखं, स्मृत्वा दुःखं नवत्वं याति। तु एषा यात्रा यत् and इह बाष्पं विमुच्य बुद्धिः प्राप्तानृण्या प्रसादं याति। बद्धमूलः अनुरागः दुःखं, बद्धमूलः अनुरागः त्यक्तुं दुःखं। बद्धमूलः अनुरागः इत्युक्ते अत्यन्त बद्धमूलः, मूल इत्युक्ते किम्? अत्यन्त तस्य दृढतया यः अनुरागः प्रीतिः अस्ति, दृढेन love that has its the deep rooted passion, बद्धमूलः। अनुरागः प्रणयः अथवा प्रीतिः, त्यक्तुम् अत्यन्त दुःखम्। एतत् भवान् वदति विधि विलासः इति एवं सर्वं, किन्तु बहु कष्टं भवति, किं न जानाति मम विषयम् इति वदति। स्मृत्वा पुनः स्मरणेन
दुःखं नवत्वं याति। पुनः पुनः तस्याः विषये स्मृत्वा मम मनः नवत्वं याति इत्युक्ते इदमिदानीं नूतनत्वं प्राप्नोति इत्युक्ते एतत् सर्वम् इदमिदानीं घटितघटना इति। I am having remembered it again and again. I feel that this incident has happened very recently. Esha yatra, but it's here. So esha yatra. This yatra is ityukte etat jivanam athava lokastitihi. That which is here. Yatiha. That means my state, what I have been experiencing here. Bashpam vimuchya. That I have to shed my tears. Whatever I can ease my burden only after shedding tears. That have to be. That means for how many days I have to do this. That uh, I do not know. But definitely that will happen only after I relieve myself after shedding tears. Vimuchya parityajya buddhihi ityukte mama buddhihi praptanranya. It will shed the tears that is duly, that has to be shed. Only then prasadam yati. सः किं वक्तुम् इच्छति इत्युक्ते भवान् तु वदति विधेः एतत् कार्यम् एतद् अपरिहार्यः एषः अपरिहार्यः एवं सर्वं वदति किन्तु पुनः पुनः स्मृत्वा अस्मिन् विषये मम मनसि दुःखं तु भवति अनन्तरम् अश्रूणि अपि नेत्रे अश्रूणि अपि आगच्छन्ति किन्तु एतस्य परिहारः एवमेव पुनः पुनः अहं दुःखम् अनुभूय अश्रूणि पातयित्वा एव तस्य समाधानः अनन्तरमेव अहं समाधानं प्राप्नोमि बुद्धिः प्रसादं याति आनरण्यम् इत्युक्ते it is relieved of its debt. That means that has whatever has to be done, after doing that only then I will get peace of mind. तदा विदूषकः सः अपि बहु खिन्नः भवति तस्यापि दुःखं भवति अश्रुपातक्लिन्नं खलु तत्र भवतो मुखं यावन्मुखोदकम् आनयामि सः उदयनस्य मुखं पश्यति अश्रुपातक्लिन्नं क्लिन्नम् इत्युक्ते that has been very sad and very looking very sad only ashrupata because of shedding tears. Probably the king would have cried a lot remembering Vasavadatta and naturally his face is very very sad, looking very sad, eyes are all swollen. Therefore before Padmavati comes Vidushaka somehow wants to make the king as he was earlier, like she should not make out that he has cried. अश्रुपातक्लिन्नं खलु तत्र भवतो मुखम् अतः यावन् मुखोदकम् आनयामि मुखोदक इत्युक्ते मुखं प्रक्षालयितुं जलम् आनयामि इति सः वदति उक्त्वा सः प्रायः गच्छति पद्मावती आर्ये बाष्पाकुलपटान्तरितम् आर्यपुत्रस्य मुखं यावन् निष्क्रामामः Padmavati thinks, yes, this is the right moment to escape from here because they have been almost, they are inside the Lata Mandapa. They cannot come out. Ruddha Vayam iti tatra purvam uktavati. We have been imprisoned. Neither can we go out nor can we come in front of the king. Tatha asit tesham sthitihi, tasam sthitihi. Atah savadati vasavadatam arye. बाष्पाकुलपटान्तरितम् आर्यपुत्रस्य मुखम् इदानीं कथमस्ति बाष्पेण अश्रुपातेन तस्य मुखं पटान्तरितं that means like a curtain. Even the other day I told how the tears blur our vision. बाष्प आकुलपटान्तरितम् आर्यपुत्रस्य मुखं because of these tears he cannot see properly. यावन् निष्क्रामामः वयम् इतः गच्छामः इति सा सूचयति अत्र स्थगयामः प्रश्नाः सन्ति वा
पूर्णिमा तु प्रतिदिनं अस्ति। अस्तु भगिनि। नमो नमः महोदय। न श्रूयते भगिनि, किञ्चित् उच्चैः वदतु। नमो नमः महोदय। नमः। कथायोगः नृशंसेन विसंवादितः इत्युक्ते Katha yoga is this nice dialogue. That's all. Nrishamsa is with his this cruel in the sense he doesn't have any mercy on the king, and this merciless fellow. And I have a doubt. Why Udayana also asked Vidushaka whether he likes Vasavadatta or Padmavati? No, because What is as a his friend. Okay, भवत्याः प्रश्नः कः? Why Udayana asked Vidushaka? Vidushaka is his close friend. Earlier, Vidushaka, Vasavadatta, Vidushaka, they were all in the palace in Vatsadesha. As a friend, he is asking, oh, now tell me, whom do you like most, my first wife or second wife? Just this is a matter of as a friendship. Earlier, Vidushaka asked the same question, and I will vouch on my friendship, you tell me. Though it is Udayana's wife, just he is asking. This happens. You don't you ask your friend whom do you think is better, like that. Okay. And the last question, Prapta Nrunya, what is the Sandhi-cheda? Prapta Anrunya. Prapta Anranya. Rina is something debt or something that you owe. Prapta Anranya means only after shedding my tears I'll be relieved of this debt of this grief. Clear. धन्यवादः महोदय. अस्तु. राम महादेव. नमस्ते. नमस्ते. स्निग्धभोजनम् इत्युक्ते घृतसंयुक्तभोजनम् इति सत्यं. स्निग्ध इत्युक्ते तत्र तैलं घृतं, स्नेह इत्युक्ते तिलमपि भवति, तैलमपि भवति, घृतमपि भवति. एनिथिंग that has fat. Sneha, that word also has come, that like chipakna, they say, that has that binding property that sticks to us. So sneha, that is that. With that sneha, that the same thing. We cling to each other. We cling to our friends. That friendship, that word also has come by that. Snigdha bhojanam is, that is fried. That has usually delicacy, any delicacy. When you fry means you to increase the taste, that is done. That's all. It can be sweet. ललिता सहस्रनामे अस्ति स्निग्धोदरप्रिया इति. तत्र तदेव. That means घृतसंयुक्तभोजनम् इत्येव. सत्यं. This ghee, this gudaha athava sharkara, when all these combine, naturally it will enhance the taste. स्तोत्रेषु एवमेव स्तोत्रेपि संस्कृतपदानां परिचयः, ज्ञानं प्राप्तुं शक्यते. अस्तु महोदय. It's very good that you tell all these. It's interesting. Whatever you feel, it is not always to ask doubt. If you want to share something related with that, yatha mahodayah karoti, tadapi swagatam. It is not that you always you should have a doubt. अत्र तु परस्परविचारविनिमयः अपि भवति, अथवा यद् मया न ज्ञायते तदपि ज्ञातुं, कदाचित् शङ्करी भगिनी अपि तथा किमपि नूतनविषयं वदति, रीति भगिनी सा प्रेषयति विविधवृक्षाणां विषये, सा बहु तद्विषये अत्यन्तनिपुणा अस्ति. सा अपि यत् ज्ञानम् अस्ति तद् कदाचित् वदति.
ज्ञानम् एवमेव परस्पर वदामः खलु आचार्यात् पादमादत्ते पादं शिष्यः स्वमेधय पादं सब्रह्मचारिभ्यः इति। अत्र वयं यदा परस्पर विनिमयं कुर्मः तदा ज्ञानम् इतोपि वर्धते। वन्दना वन्दना अस्तु भगिनि, यू केन् अनम्यूट। नमस्ते महोदय। नमस्ते। महोदय पुरोभागिता इत्युक्ते किम्? Puroභagita is repeatedly forcing somebody, pestering to tell the answer, or Okay. not answer. If you are very stubborn and if you do not give up easily, that is Puroභagita. Okay, got it. Impertinence. अच्छा। एवमेव पुनः पुनः यद् आग्रहं कृतं कदाचित् बालाः अपि तथा कुर्वन्ति खलु, यत् ते इच्छन्ति पुनः तस्य पुनः पृच्छति। एवमेव they don't give up easily. हाँ That is Puroභagita. This हाँ Vidushaka is pestering the हाँ king to tell the हाँ, answer. asking, yes, got it. धन्यवादः महोदय। प्रश्नाः, अन्ये प्रश्नाः सन्ति चेत् वदामि, नो चेत् अत्र स्थगयामः। अस्तु, मीता वदतु, पृच्छतु। नमस्ते महोदय। नमस्ते। अनेन परिहासेन। Parihasa is they're teasing each other. Banter. Just like for jokingly they're talking and teasing each other, pulling each other's leg. That is parihasa. And anatikramaniyah? Anatikramaniyam, that cannot be skipped. Okay. Fate cannot be trespassed. Okay. You cannot avoid तथा। धन्यवाद महोदय। धन्यवादाः भगिनी, शङ्करी भगिनी। अस्तु अस्तु, अत्र स्थगयामः। But I'll be happy if there is more interaction. यतः सर्वदा संशयः भवेत् इति न। अस्तु, अत्र रीति भगिनी, please share your thoughts. I got really excited when Snigdha was mentioned. Excuse me, my voice is not too good. I was desperate to get into the class and I'm so glad I got in. But Snigdha appears in chapter 17.8. Says, Ayuhu sattva valarogya sukha priti vivardhanaha rasyaha snigdhaha sthira hridya ahara satvika priyaha. This was Lord Krishna's. Very good observation. I read the Bhagavad Gita and so I remembered, and I was desperately looking for which chapter. I just found I'm really excited to share. So thank you. Very good, Bhagini. I'm so pleased. Yeah. I It's really nice that appreciate people are this asking. gesture of yours. All those who are sharing anything extra other than this, because see, that is how you learn a new word. Actually, it is not learning a new word. You are applying to the known where you have heard earlier. Then children learn this way. Whatever they hear, they try to apply it to the another similar situation. Yeah. That is how I always tell, learning should happen. Everything as a new this thing, you cannot store so much in our brain because we have so many unnecessary things here. So new things means they repel. So what you can do is you have to relate to known thing, then you will remember for a long time. Astu Kishore Mahadaya. Dhanyavadah Bhagini. Not at all. Mahadaya vadatu. Can you hear me? Yes, sir. I have a question about that word, Mahabrahman. Actually, Mahabrahmana is not in praise. Yeah, that's what I was going to ask. That is actually who is a bad Brahmin. Mahabrahmana is not a word of praise.
here he is jokingly telling him, okay, okay. So he is saying it because he is his It is not a word of praise. Just as he had pulled his leg, the I see. king's this thing. So And he he is could say also that- using. could say that because he's the friend. Yes. Okay, thank you. That's what my confusion was, because I knew Mahabrahman is not a Mahabrahmana is not a word of praise. Thank Though it appears to be a great Brahmana. When we go by the meaning, it is not so. Sarve bhavantu sukhinah, sarve santu niramayaah, sarve bhadrani pashyantu, ma kaschid dukkha bhag bhavet. Om shanti shanti shantihi. धन्यवादाः. शुभरात्रिः. परश्वः 6:30 पुनर्मिलामः.